श्रिया सह विष्णवे आवाहयामि स्थापयामि मया सह शिवाय आवाहयामि स्थापयामि अभिलक्ष्मीक्षुं शिवहाय आवाहयामि स्थापयामि ओम महिषाय आवाहयामि स्थापयामि श्रीकोणे आवाहयामि स्थापयामि नंदजाये आवाहयामि स्थापयामि दंतकाये आवाहयामि स्थापयामि हेतवे कुंडे हरि ओम नमः पार्वती अथ वेदिकाः मन्त्रपाठं कुर्यात् धियोगस्वाविराजते सुरोगकृत्नमूतये सुदुहामिव गोदुहे जुहोमसिद्य विद्यवे उपनस्समनागहि सोमस्य गोमपाः पिबा गोदा इत्येव मदाः अथानो अन्तमानां विद्यामसुमतीनां मानो अधिक्ष आगहे करेहि विक्रमस्य नमिन्द्रप्रयाहि विस्फुरितं यस्ते सखिभ्य आवरम् उदक्रमन्तु नो निधो निरण्यतस्य दारता तथा न इन्द्र इत्युवाह पुरुषंसानमो विधानन्हादक्षस्य दारथः नाविष्टाविश्रुतिप्रदा वीणानागमदग्निनायोनाविदस्य शीलतं पारं सोममिदा विधा आयाहि सुषुमाहीत इन्द्रं सोमं पिबा इमम् एनं बर्हिषदो मम आत्वा ब्रह्मायुधा हरिवहतामिन्द्रः केशिना उपब्रह्माणिनस्मिनो ब्रह्मणस्त्वायुधा वयं सोमपानिन्द्रः सोमम् જોઈ ગયો છે આ જોતા અમને ચોક્કસ એવી ખાતરી છે કે હવે અગ્નિનારાયણ પ્રજ્વલિત થશે એમાં કોઈ સંદેહ નથી ટૂંક સમયમાં આપણી વચ્ચે અગ્નિનારાયણ પ્રજ્વલિત થશે એ જ ભાવ સાથે ફરીથી આપણે ભગવાનના નામનું એક ભાવથી હૃદયપૂર્વક સંકીર્તન કરીએ શ્રી દ્વારિકાધીશ કી જય યજ્ઞશાળામાં બેઠેલા યજમાનો તો બધાય ધૂન બોલે જ છે તો મને અહીંયાથી દેખાય પણ ઓલી બાજુ બહાર બેઠા ને એ બોલે કે નહીં એ દેખાય તો નહીં એટલે સંભળાય ખરી એટલે બધા ધૂન બોલે તો સંભળાય અને ખબર પડે કે નાના બધાનું ધ્યાન તો છે અને ભગવાનની રાહ બધા જોઈ રહ્યા છે આવો દ્વારકાનાથને આપણે બધા યાદ કરીએ બોલો શ્રી દ્વારિકાધીશ કી જય હે દ્વારિકાનાથ મારા કૃષ્ણ મુરારી વાલા કૃષ્ણ મુરારી હે દ્વારિકાનાથ મારા કૃષ્ણ મુરારી કૃષ્ણ મુરારી વાલા રૂકમણીના નાથ મારા કૃષ્ણ મુરારી વાલા કૃષ્ણ મુરારી अग्निर्नरितपिष्पन्तपानो देव रक्षसः अप्रोविपाण्डिहवने महाकशी भीमस्पायुद्रोणायुः अग्निर्वस्वदो सुस्तिप्रन्द्राधो उद्यावसोराधांसिकोनयस्यदायस्तमग्नेरधिरशीलागाधन्तु चेतुनः त्वानित्सप्रधाश्चग्नेरादर्वीनकविः त्वं विप्रासंसैनादिव आविवासन्ति वेदसः मानो अग्नेवयो विदं प्रयीपावति
यो विश्वादेते वसुहोतामन्द्रोदनानां माधो न पात्रा प्रथमान्यस्मै प्रस्तोमायं प्रज्ञये येनावो अग्निर्नमस्सोर्यो न पातमाहुवे प्रियञ्चेतीष्टमरतिं स्वधरं विश्वस्य दूतममृतम् सेवनेषु मात्रेषु सन्त्वामर्ताज इन्दुनो गिराः अग्निरुक्षे पुरोहितो ग्रामाणो बर्हिरध्वरे ऋचायामि मरुतो ब्रह्मणस्पते देवा अवो वरेण्यमग्निमीश्वावशोकाथा विश्चिरशोचसम् अग्निम्राये पुरमेढश्रुतन्नरो सुगीतये सदी श्रुति सुत्कर्णवन्निमिदेवैरग्ने सयावभिः आसीदतु बर्हिषि मित्रोर्यमा प्रार्थयाविर्भद्रे हृदयवैर्दासो अग्निदेव इन्द्रो न मज्मनो अनुमातरं पृथ्वीं विवाविते तस्थौ नागस्य कर्मणि अधज्मो अधवादिवो विहतो रोचनो दधी मया वर्धस्व तन्वागीराममजानं पुत्रनोपिण कायमानो वर्णात्मन्मातृगन्नापः न तत्कायमग्निस्तु वीर्यस्येहेन हि सौभाग्यस्य राय ईशे स्वपत्यस्तमनसानां त्वमग्ने गृहपतिष्ठं होता नो अध्वरे त्वं होता द्वारप्रचेताय श्रीयासीतवार्यं सखायस्त्वामविमहे देवमर्ता स ऊतये अपां न पात शुभगं शुक्रदूतिमनेहसम् ओम होया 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 पीवा स्वाहा ओजो हाउ